ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णुः परं प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तच्छान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। श्रीमन्कृपाजलनिधे कृतसर्वलोकसर्वज्ञशक्तनतवत्सल सर्वशेषिन् स्वामिन् सुशीलसुलभाश्रितपारिजात श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। आनूपुरार्पितसुजातसुगन्धिपुष्प सौरभ्यसौरभकरौ समसन्निवेशौ सौम्यौ सदानुभवनेऽपि नवानुभाव्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सद्यो विकासि समुदिद्वरसान्द्रराग सौरभ्यनिर्भरसरोरुह साम्यवार्ताम् सम्यक् सुसाहसपदेषु विलेखयन्तौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। रेखामयध्वजसुधाकलशातपत्र वज्राङ्कुशाम्बृहकल्पकशङ्खचक्रैः भव्यैरलङ्कृततलौ परतत्त्वचिह्नै श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। ताम्रोदरद्युतिपराजितपद्मरागौ बाहेर्महोभिरभिभूतमहेन्द्रनीलौ उद्यन्नकांशुभिरुदस्तशशाङ्कभाषौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सप्रेमभीतिकमलाकरपल्लवाभ्यां संवाहनेऽपि सपदि क्लममाददानौ कान्ताववान्मनसगोचरसौकुमार्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। लक्ष्मीमहीतदनुरूपनिजानुभाव नीलादिदिव्यमहिषीकरपल्लवानाम् आरुण्यसङ्क्रमणतः किल सान्द्ररागौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। नित्यानमद्विधिशिवादिकिरीटकोटि प्रत्युप्तदीप्तनवरत्नमहप्ररोहैः नीराजनाभिधिमुदारमुपाददानौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। विष्णुपदे परमयित्युदितप्रशंसौ यौ मध्व उत्स इति भोग्यतयापि पात्तौ भूयस्ततेति तव पाणितलप्रतिष्ठौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। पात्ताय तत्सदृशसारथिना त्वयैव यौ दर्शितौ स्वचरणौ शरणं व्रजेति भूयोऽपि मह्यमिहतौ करदर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। मन्मूर्धिनि काल्यफने विकटाटवीषु श्रीवेङ्कटाद्रिशिखरे शिरसि श्रुतीनां चित्तेऽप्यनन्यमनसां सममाहितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। अम्लानहर्ष्यदवनीतलकीर्णपुष्पौ श्रीवेङ्कटाद्रिशिखराभरणायमानौ आनन्दातिकिलमनोनयनौ तवैतौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। प्रायप्रपन्नजनता प्रथमावगाह्यौ मातुस्तनाविव शिशोरमृतायमानौ प्राप्तौ परस्परतुला मतुलान्तरौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सत्तोत्तरैः सतत सेव्यपदाम्बुजेन संसारतारकदयाद्रदृगञ्चलेन सौम्योपयन्तृमुनिना मम दर्शितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। श्रीशस्त्रिया घटिकया त्वदुपायभावे प्राप्ये त्वयि स्वयमुपेतया स्फुरन्त्या नित्याश्रिताय निरवध्यगुणाय तुभ्यं स्याङ्किङ्करो वृषगिरीश न जातु मह्यम् इति श्रीवेङ्कटेश्वर प्रपत्ति